नमस्कारः। अद्य वयं पाठ्यपुस्तकं सहायकपुस्तकं च इति अस्मिन् सन्दर्भे चर्चां कुर्मः। विशेषतया यदि वयं शिक्षाक्षेत्रं पश्यामः तर्हि अस्माकं सर्वेषां मनसि एकमेव चिन्तनं प्रमुखतया आगच्छति, तद्भवति पाठ्यपुस्तकं। पाठ्यपुस्तकं विना शिक्षायाः आधुनिकस्वरूपस्य कल्पनामपि कर्तुं न शक्नुमः। अतः यदि कोऽपि शिक्षकः पाठयितुं गच्छति ततः प्राक् तस्य हस्ते पाठ्यपुस्तकं निश्चयेन भवेत्। पाठ्यपुस्तकं विना सः एकम् अपि पदं प्रसारयितुं न शक्नोति। अतः अस्मिन् पाठे वयं पाठ्यपुस्तकस्य के गुणाः, शिक्षकरूपेण पाठ्यपुस्तकं कथं द्रष्टव्यं, पाठ्यपुस्तकस्य उद्देश्यं किं, तत्सर्वं जानीमः। अत्र अस्मात् पाठात् अध्येतारः केषुचित् विषयेषु स्पष्टीकरिष्यन्ति। ते विषयाः वा ते स्पष्टीकरणीयाः विषयाः एवं भवन्ति। पाठ्यपुस्तकं सहायकपुस्तकं च इत्येताभ्यां कः अभिप्रायः इति अध्येतारः स्पष्टीकरिष्यन्ति। औपचारिकशिक्षाव्यवस्थायाम् एतयोः महत्त्वम् आवश्यकतां च प्रतिपादयिष्यन्ति। पाठ्यपुस्तकस्य सामान्योद्देश्यानि विशिष्टोद्देश्यानि च स्पष्टीकरिष्यन्ति। पाठ्यपुस्तके अवधातव्यान् बिन्दून् स्पष्टीकरिष्यन्ति। पाठ्यपुस्तकस्य निर्माणसिद्धान्तान् स्पष्टीकरिष्यन्ति। पुनः पाठ्यपुस्तकस्य निर्माणपक्षान् च स्पष्टीकरिष्यन्ति। तर्हि पाठ्यपुस्तकेन कः अभिप्रायः? तत्र एवं प्राप्यते, सामान्यतः पाठ्यं च तत् पुस्तकम् इति पाठ्यपुस्तकम्। अस्मिन् अर्थे किमपि पुस्तकं यत् पठनपाठनयोग्यं वर्तते तत् पाठ्यपुस्तकम् इति कथयितुं शक्यते। रिहलोर्-ण्यत् इति अष्टाध्याय्याः सूत्रम् अस्ति। अनेन सूत्रेण पठ् धातोः ण्यत् प्रत्ययेन पाठ्यम् इति रूपं निष्पद्यते। अस्य अर्थः पठनीयम् इति। आङ्ग्लभाषायां टू बी रीड और स्टडीड इति। किन्तु औपचारिक शिक्षा व्यवस्थायाः प्रसंगे पाठ्यक्रमस्य अंगत्वेन कयाचित् शैक्षणिक संस्थया विद्यालयस्य अथवा महाविद्यालयस्य स्तरे अनुमोदितं पुस्तकम् एव पाठ्यपुस्तकम् इति मन्यते। यथा गणितपाठ्यपुस्तकं, विज्ञानपाठ्यपुस्तकं, समाजविज्ञानपाठ्यपुस्तकं, भाषापाठ्यपुस्तकम् इत्यादीनि। तर्हि अत्र किञ्चित् प्रश्नः भवति, पाठ्यपुस्तकं किम्? अवधातव्यं, भाषाशिक्षणसन्दर्भे औपचारिक शिक्षण अधिगम प्रक्रियायाः
चत्वारि आधारभूतकौशलानि यथा श्रवणं, भाषणं, पठनं, लेखनं च अधिकृत्य एकम् आधारभूतसाधनं, न तु केवलं साधनं। मूलतः लिपि आधारित पाठ्यसामग्री व्याकरणस्य अनुप्रयोगः च। किमर्थं पाठ्यपुस्तकम्? तर्हि वयं पश्यामः, यदा कक्ष्यां प्रविशामः, कक्षायां छात्राः भवन्ति, तेषु छात्रेषु अपि भिन्न भिन्न स्तरीयाः छात्राः भवन्ति। तत्रापि केचन छात्राः दुर्बलस्तरीयाः भवन्ति, केचन उच्चस्तरीयाः भवन्ति, पुनः केचन सामान्यस्तरीयाः भवन्ति। तेषु 15% 20% छात्राः दुर्बलस्तरीयाः भवन्ति, पुनः 15% 20% छात्राः उच्चस्तरीयाः भवन्ति। किन्तु अधिकछात्राः अर्थात् 60% 70% छात्राः सामान्यस्तरीयाः भवन्ति। अतः शिक्षकेन ज्ञातव्यं यत् पाठ्यपुस्तकस्य निर्माणं सामान्यस्तरीयाणां कृते भवति। एतत् सर्वं ज्ञात्वा पाठ्यपुस्तकस्य सन्दर्भे केचन बिन्दवः अवधातव्याः भवन्ति। यथा पाठ्यवस्तु। पाठ्यवस्तु विना पाठ्यपुस्तकस्य निर्माणं भवितुं न शक्नोति। अतः आदौ पाठ्यवस्तु किम् अस्ति इति ज्ञातव्यं भवति। छात्राणां स्तरानुगुणं मानसिकयोग्यतां मनसि निधाय पाठ्यवस्तु पाठ्यपुस्तके भवेत्। छात्राणां पूर्वज्ञानस्य आधारेण पाठ्यवस्तु स्यात्। अर्थात् यदि पञ्चमकक्षायाः पाठ्यपुस्तकम् अस्ति, तर्हि चतुर्थकक्षायां तेषां पाठ्यवस्तु किम् आसीत्, तस्य आधारेण पञ्चमकक्षायाः पाठ्यपुस्तकस्य निर्माणं करणीयम्। पुनः पाठ्यवस्तु शिक्षोद्देश्यानां परिपूरकं स्यात्। अर्थात् अस्माकं शिक्षायाः उद्देश्यं किम्, तस्य उद्देश्यस्य सिद्ध्यर्थं पाठ्यवस्तुनः चयनं करणीयं भवति। अपरं भवति भाषाशैली। यशपाल कमिटी द्वारा उक्तमस्ति यत् शिक्षा विना बोझ के, अर्थात् भारं विना शिक्षा भवेत्। पाठ्यपुस्तकं छात्राणां कृते भाररूपेण न भवेत्। तत्रापि पाठ्यपुस्तकस्य भाषा एव भाररूपेण कदाचित् भवति। अतः पाठ्यपुस्तकस्य भाषाशैली छात्राणां स्तरानुगुणं भवेत्। तत्रापि भाषा शुद्धा, स्पष्टा, सरला च भवेत्। विशेषतया पुस्तकस्था भाषा प्रवाहरूपा स्यात्। पुस्तकस्थाः शब्दाः, भाषा च छात्राणां कृते भारभूताः न भवेयुः। अपरः बिन्दु आगच्छति चित्राणि। पाठ्यपुस्तकं यदा वयं निर्मामः तदा चित्रम् एकं महत्वपूर्णं तत्त्वं भवति। चित्रद्वारा वयम् अग्रे तस्य विषयस्य बोधनं कारयितुं शक्नुमः। पाठ्यविषयस्य बोधनाय चित्राणां प्रयोगः भवति। अत्र अवधातव्यं
यत् पाठ्यपुस्तके चित्राणि केवलं शोभावर्धकानि छात्राणां रुच्युत्पादकानि च न, अपितु पाठे विद्यमानानां कठिनविषयाणां बोधनाय नूतनशब्दानां परिचयार्थं च भवति। अतः शिक्षकेन अवगन्तव्यं यत् पाठे किमर्थं चित्रस्य प्रयोगः कृतः, चित्रे के विषयाः सन्ति, चित्राणां द्वारा कीदृशानां वाक्यानां संरचना भवितुं शक्यते इति शिक्षकेन ज्ञातव्यं भवति। अपरः विषयः आगच्छति अभ्यासः। पाठ्यपुस्तके अभ्यासानां महत्त्वम् अधिकं दृश्यते। अभ्यासः मूल्याङ्कनस्य एकः प्रकारः भवति। अनेन पठितस्य अवबोधनं जातं न वा इति ज्ञातुं शक्यते। पुनः च पठितस्य सुदृढीकरणं क्रियते। अभ्यासेन छात्रः लक्ष्यपूर्तिं प्रति नीयते। अभ्यासस्य प्रकारः भिन्नः भिन्नः भवति। अत्र सरलात् कठिनं प्रति एते अभ्यासाः निर्मिताः भवन्ति। आदौ सरलः अभ्यासः, अनन्तरं क्रमशः कठिनः अभ्यासः तत्र पाठ्यपुस्तके दीयते। शिक्षकेन एतद् अपि ज्ञातव्यं भवति। अग्रे पश्यामः। अत्र यद्यपि वयं पाठ्यपुस्तकं पश्यामः, तथापि केचन विषयाः तत्र तादृशाः भवन्ति ये विषयाः अतिरिक्तविषयाः सन्ति, अर्थात् तत्र तेषां परीक्षाविषये सम्बद्धाः न सन्ति। अत्र अतिरिक्तसामग्री इति उच्यते। पाठ्यपुस्तके काश्चन अतिरिक्तसामग्र्यः निश्चयेन भवन्ति। एतासां प्रयोगः कथं करणीयः? एताः सामग्र्यः छात्राणां शिक्षकाणां च योग्यताविस्ताराय प्रदीयन्ते। पुनः विशेषतया तादृशेभ्यः छात्रेभ्यः ये छात्राः सामान्यतः उपरि सन्ति। अतः शिक्षकेन एतासां सामग्रीणां सदुपयोगः करणीयः। अग्रे केचन अन्यविचाराः भवन्ति ये विषयाः पाठ्यपुस्तके भवन्ति। पाठ्यपुस्तकं छात्रकेन्द्रितं भवेत्। योग्यनागरिकाणां निर्माणे पाठ्यपुस्तकं समर्थं स्यात्। अधीतविषयस्य कृते अभ्यासस्य अवसरप्रदायकं स्यात्। पाठ्यपुस्तकं पाठनात् प्राक् शिक्षकाः विशेषतया पाठ्यपुस्तकस्य भूमिकाम्, उद्देश्यानि, सिद्धान्तान् च जानीयुः। विशेषतया प्रत्येकं पाठस्य भूमिकां, लक्ष्यम्, उद्देश्यं च पठित्वा एव पाठयोजनायाः निर्माणं शिक्षकाः कुर्युः। अत्र पाठ्यपुस्तकस्य मूल्याङ्कनस्य सन्दर्भे केचन महत्त्वपूर्णाः चिन्तनीयाः विषयाः सन्ति। प्रथमं, शिक्षकेन प्रष्टव्यं, स्वात्मना प्रष्टव्यं भवति, छात्रस्तरानुगुणं पुस्तकम् अस्ति उत न। अनन्तरं पाठ्यपुस्तकस्य उद्देश्यानि कानि? अपरं प्रतिपाठम् उद्देश्यानि कानि? एकं तु पाठ्यपुस्तकस्य उद्देश्यम्, अपरं प्रत्येकं पाठस्य किम् उद्देश्यम् अस्ति। अनन्तरं पाठानां स्वरूपं किम्? यः पाठः तत्र दत्तः अस्ति
तस्य किं स्वरूपम् इति शिक्षकेन ज्ञातव्यं भवति। अनन्तरं पाठानां प्रस्तुतीकरणं कथम् अस्ति, का प्रक्रिया तत्र स्वीकृता अस्ति। अनन्तरं छात्राणाम् अपेक्षित व्यवहार परिवर्तनाय कीदृशानि कार्याणि सन्ति, अर्थात् वयं यत् उद्देश्यं मनसि निधाय पुस्तकस्य रचनां कुर्मः, तस्य उद्देश्यस्य परिपूरणाय तत्र किं कार्यं दत्तमस्ति तदपि शिक्षकेन ज्ञातव्यं भवति। पाठाः पूर्वज्ञानस्य आधारेण निर्मिताः उत न, पाठानां क्रमः कः। पुनः पाठ्यपुस्तके अग्रिमस्तरस्य सिद्धतायै सूचनाः सन्ति उत न, पाठ्यपुस्तके शिक्षकेभ्यः कीदृश्यः सूचनाः सन्ति, पाठ्यपुस्तके छात्रेभ्यः कीदृश्यः सूचनाः सन्ति, पाठानां शीर्षकाणि किमर्थम्, पाठ्यपुस्तके चित्राणाम् आवश्यकता का, चित्राणि किं निर्दिशन्ति, अभ्यासानां प्रकारः कीदृशः, पाठ्यपुस्तके अतिरिक्त सामग्री का अस्ति, पाठ्यपुस्तकस्य माध्यमभाषा का। एतेषु विषयेषु शिक्षकेन अवधानं दातव्यं भवति। पुनः पाठ्यपुस्तकस्य साहाय्येन संस्कृतशिक्षकेन करणीयानि कार्याणि। पूर्वं ये प्रश्नाः आगताः, तान् प्रश्नान् मनसि निधाय शिक्षकेन किं करणीयम्। प्रथमः, प्रत्येकं वर्णम् अधिकृत्य सन्दर्भानुगुणम् उच्चारणाभ्यासः। अपरं, संस्कृत पठन लेखन भाषण नैपुण्यस्य विकासः। अपरं, संस्कृतस्य भाषिक तत्त्वानां प्रयोगः स्पष्टीकरणं च। संस्कृत साहित्यस्य परिचयः, संस्कृत साहित्ये निहितानां जीवनमूल्यानां परिचयः। पुनः शब्दावल्याः संवर्धनम्, शब्दार्थस्य स्पष्टीकरणं, छात्राणां मातृभाषायाः अथवा क्षेत्रभाषायाः संस्कृतस्य च मध्ये साम्य प्रदर्शनम्, संस्कृतवर्तन्याः शुद्धलेखनस्य क्षमतायाः विकासः, वाक्यनिर्माण प्रक्रिया ज्ञानम्, पुनः क्रियापदानां प्रयोगः। एवं एतादृशानि कार्याणि शिक्षकेन करणीयानि भवन्ति। अधुना किञ्चित् वयं पद्यपाठन संदर्भे आवश्यकानि सोपानानि कानि तानि पश्यामः। अत्र अवधातव्यं, यदा पाठ्यपुस्तकं भवति तदा निश्चयेन अवधातव्यं तत्र के विषयाः भवन्ति। तत्र पद्यपाठः भवति, गद्यपाठः भवति, कथा भवति, नाटकं भवति। पुनः एते पाठाः व्याकरणस्य प्रयोगात्मक पाठाः भवन्ति। अतः व्याकरणस्य कथं पाठनं शिक्षकेन करणीयं तदपि शिक्षकेन अवधातव्यं भवति। अधुना किञ्चित् पद्यपाठन संदर्भे केषु विषयेषु अवधानं दातव्यं तत् पश्यामः। एकं पद्यं स्वीकुर्मः। वृत्तं यत्नेन संरक्षेद् वित्तमेति च याति च, अक्षीणो वित्ततः क्षीणो वृत्ततस्तु हतो हतः।
पद्यवाचनस्य आवश्यकानि तत्त्वानि अवधातव्यानि भवन्ति। आदौ तु गतिः, अनन्तरं यतिः, लयः, आरोहः, अवरोहः, भावः, भंगिमा। एतेषु विषयेषु पद्यवाचन संदर्भे अवधानं दातव्यं भवति। पुनः पदच्छेदः, श्लोकस्य वाचनं यथा तत्त्वं कृतम्, अनन्तरम् एतस्य बोधनाय पदच्छेदः आवश्यकः भवति। यथा अस्यैव श्लोकस्य पदच्छेदं पश्यामः। वृत्तं यत्नेन संरक्षेत्, वित्तम् एति च याति च, अक्षीणः वित्ततः क्षीणः, वृत्ततः तु हतः हतः। एवं पदच्छेदः शिक्षकेन करणीयः। अनन्तरं प्रत्येकं श्लोकस्य अन्वयः प्रदर्शनीयः भवति। अर्थात् यदा शिक्षकः पाठयितुं गच्छति तदा तस्य श्लोकस्य अन्वयः कः तस्य उपरि अपि अवधानं दातव्यं भवति। यथा अस्य श्लोकस्य अन्वयः एवं भवति। वृत्तं यत्नेन संरक्षेत्, वित्तम् एति च याति च, क्षीणः अक्षीणः वृत्ततः क्षीणः तु हतः। अनन्तरं प्रत्येकं पदस्य कः अर्थः तदपि शिक्षकेन बोधनीयः भवति। पदपरिचयः कारणीयः भवति। यथा अत्र वित्तम् इति आदौ एकं पदम् अस्ति। एतस्य परिचयः कः, अर्थात् मूलशब्दः कः, तद् शिक्षकेन छात्राणां पुरतः उपस्थापनीयः भवति। यथा वृत्तम् इत्यस्य वृत्त इति मूलशब्दः, अयं शब्दः अकारान्तः शब्दः, नपुंसकलिङ्गे एतस्य प्रयोगः अस्ति। पुनः अत्र अस्मिन् श्लोके द्वितीया विभक्तौ एकवचने प्रयोगः अस्ति। एवं प्रत्येकं शिक्षकः प्रत्येकं श्लोकस्य प्रत्येकं पदस्य पदपरिचयं पदार्थं च छात्राणां पुरतः उपस्थापयेत्। कथं भावस्य अवबोधनं करणीयं तस्मिन् विषये अपि शिक्षकेन अवधानं दातव्यं भवति। यथा अस्यैव श्लोकस्य वयं पश्यामः। संरक्षेत् अर्थात् संरक्षणीयं। शिक्षकः अत्र छात्राणां कृते प्रश्नं कुर्यात्। कथं प्रश्नः करणीयः, केन रक्षणीयं? तत्र उत्तरं मानवेन रक्षणीयम्। मानवेन किं रक्षणीयं? मानवेन वृत्तम् अर्थात् चरित्रं रक्षणीयम्। मानवेन वृत्तं कथं रक्षणीयं? मानवेन यत्नेन वृत्तं रक्षणीयम्। एवं शिक्षकः भावावबोधनं कुर्यात्। एवं क्रमेण अनन्तरं तात्पर्यम् अपि शिक्षकेन वक्तव्यं भवति। यथा एतस्य श्लोकस्य तात्पर्यं वयम् एवं प्राप्नुमः। मानवेन चरित्रं प्रयासपूर्वकं रक्षणीयं, परन्तु सः धनं यत्नेन रक्षयति। धनं तु आगच्छति
गच्छति च। यदा धनं नष्टं भवति तदा किमपि नष्टं न भवति, परन्तु यदा चरित्रं नष्टं भवति तदा सर्वं नष्टं भवति। चरित्रहीनः मानवः मृतः एव। एवं तात्पर्यं वक्तव्यम्। पद्यपाठन संदर्भे विशेषतया अवधानं दातव्यं। तत्र छन्दः किम् अस्ति, यतोहि तत्त्वेषु अस्माभिः पूर्वमेव पठितं, तत्र लयः अपेक्षते। अतः छन्दः ज्ञातव्यं भवति। यथा अस्मिन् श्लोके प्रयुक्तं छन्दः अनुष्टुप् इति अस्ति। अस्य लक्षणं किम्? अस्य लक्षणम् एवमस्ति। श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघुपञ्चमं द्विचतुष्पादयोर्ह्रस्वं सप्तमं दीर्घमन्ययोः। एवं प्रत्येकं शिक्षकः छात्राणां पुरतः श्लोके प्रयुक्तं छन्दः किम् अस्ति इति वदेत्, पुनः प्रयासं कुर्यात् तस्य अर्थः कः इति वक्तुम्। एवं वयं पद्यपाठन संदर्भे उक्तेषु विषयेषु विशेषतया अवधानं दद्मः। अधुना किञ्चित् गद्यपाठन संदर्भे आवश्यकानि सोपानानि पश्यामः। अत्र गद्यवाचनस्य आवश्यकानि तत्त्वानि एवं भवन्ति। तत्र शिक्षकेन यदा वाचनं करणीयं भवति तदा गतिः, यतिः, आरोहः, अवरोहः, भावः, भंगिमा एतेषु तत्त्वेषु अवधानं दातव्यं भवति। गद्यपाठने यदा वयं गद्यपाठनं कुर्मः तदा गतिः, यदि वयं वेगेन पाठयामः छात्राः किमपि न अवगच्छन्ति। यदि बहु मन्दं मन्दं पठामः तदापि छात्राणाम् अवगमनं न भवति। अतः कथानुसारं कथा कीदृशी अस्ति, कथायाः भावः कः, तस्य अनुसारं गतिः स्वीकरणीया भवति। तथैव यतिः अर्थात् विरामः, कथं विरामः स्वीकरणीयः, विरामचिह्नस्य प्रयोगः कथं करणीयः, आरोहः, अवरोहः, कुत्र स्थगनं करणीयं, कुत्र किञ्चित् मन्दगत्या वाचनं करणीयं, कीदृशे स्थाने कः भावः अस्ति, पुनः मानसिक आंगिक भंगिमा कुत्रापि अपेक्षते चेत् शिक्षकेन दातव्या भवति। एवमेव वयं गद्यवाचनस्य विषये तत्त्वानि प्राप्नुमः। अग्रे यदा वयं वाचनं कुर्मः तदनन्तरं भावावबोधनम् अपि शिक्षकेन करणीयं भवति। यतोहि एतेन विना अर्थज्ञानं न भवति। अनन्तरम् एकः विशेषः विषयः अत्र आगच्छति। कक्ष्यायां पाठ्यपुस्तकस्थ चित्राणां प्रयोगः कथं करणीयः इति। चित्राणि पाठ्यपुस्तके विशेषतया दत्तानि भवन्ति। शोभावर्धकानि चित्राणि न। प्रत्येकं चित्रं
किमपि वदति, किमपि उपस्थापयति। अत्र विशेषतया एकं चित्रं यदा पाठे भवति तस्य चित्रस्य प्रयोगः कथं करणीयः, तस्मिन् सन्दर्भे शिक्षकस्य मनसि विशेषतया केचन प्रश्नाः भवेयुः, अर्थात् छात्राणां पुरतः प्रश्नान् कुर्युः। कथं शिक्षकः चित्रं दर्शयित्वा प्रश्नं करोति, अस्मिन् चित्रे किं किम् अस्ति, प्रथमप्रश्नः। अनन्तरं छात्राः उत्तरं यच्छन्ति, यथा अस्मिन् चित्रे वयं दृष्टवन्तः, अत्र काकः अस्ति, बालिका अस्ति, गृहम् अस्ति, शय्या अस्ति, एवं छात्राः उत्तरं यच्छन्ति। अनन्तरं काकः किं करोति, चित्रस्य माध्यमेन शिक्षकः छात्रान् प्रश्नं करोति। उत्तरम् आगच्छति, काकः खादति। पुनः प्रश्नः, बालिका किं करोति, बालिका काकं पश्यति। एवं उत्तरम् आगच्छति। पुनः बालिका काकाय किं ददाति, एवं शिक्षकः चित्रं स्वीकृत्य छात्राणां पुरतः प्रश्नं करोति। चित्रद्वारा प्रश्नोत्तरं कारयित्वा अनन्तरं पाठस्य पाठने शिक्षकेन प्रयासः करणीयः। अनन्तरं कक्षायां पाठ्यपुस्तकस्थ अभ्यासानां प्रयोगः कथं करणीयः, चित्रं वयं ज्ञातवन्तः, चित्रस्य द्वारा वयं पाठं पाठितवन्तः। तद् अनन्तरं तत्र एकः विशेषः अंशः आगच्छति, सः भवति अभ्यासः इति। अभ्यासस्य प्रयोगः एवमेव न भवति, अभ्यासस्य प्रयोगः विशेषतया भवति। तत्र कानिचन उद्देश्यानि भवन्ति। शिक्षकेन अवगन्तव्यं भवति तस्य अभ्यासस्य किम् उद्देश्यं। यथा वयम् अस्मिन् अभ्यासे पश्यामः, अत्र अभ्यासत्रयमस्ति। प्रथमम् अभ्यासं पश्यामः, अत्र प्रथमाभ्यासस्य उद्देश्यं किम् अस्ति, छात्राणां पठनकौशलस्य विकासः इति एतस्य मुख्यं लक्ष्यं, मुख्यम् उद्देश्यम्। अनन्तरं संस्कृतेन उत्तरितुम् अनुप्रेरणम्, अनन्तरं संस्कृतेन भाषणकौशलस्य विकासः, अनन्तरं पाठाधिगमस्य मूल्याङ्कनम् इति प्रथमात् अभ्यासात् वयं प्राप्नुमः। द्वितीयम् अभ्यासं यदा पश्यामः, तत्रापि कानिचन उद्देश्यानि सन्ति। कानि उद्देश्यानि? संस्कृत पर्यायपदानां ज्ञानम्, अपरं पाठे विद्यमानानां पदानां ज्ञानस्य सुदृढीकरणम्, अनन्तरं चिन्तनशक्तेः विकासः, अनन्तरं संस्कृतस्य नूतनपदानाम् अभिज्ञानम् इति द्वितीय अभ्यासस्य उद्देश्यानि सन्ति। तृतीयम् अभ्यासं पश्यामः, अत्र उद्देश्यानि एवं भवन्ति। छात्राणां संस्कृतेन लेखनकौशलस्य विकासः, भाषिकक्षमतायाः विकासः, संस्कृतपदानां प्रयोगज्ञानम्। एवं वयम् अभ्याससन्दर्भे प्रत्येकम् अपि अभ्यासस्य किम् उद्देश्यम् इति अस्माभिः ज्ञातव्यं, प्रत्येकं शिक्षकेन अवधातव्यम्, अभ्यासस्य किं कार्यम्
अभ्यासस्य किं लक्ष्यम्? अनन्तरं पाठ्यपुस्तके एकः विशेषः अंशः भवति, सः भवति अतिरिक्तसामग्री। तत्र काश्चन सामग्र्यः भवन्ति याः अतिरिक्तत्वेन दत्ताः सन्ति। पाठ्यपुस्तके एतस्यांशस्य उद्देश्यानि कानि? यथा अस्माकं पाठे भाषिकविस्तारः भवति, योग्यताविस्तारः भवति। एतादृशानां लक्ष्यं किम्, उद्देश्यं किम्, किमर्थं पाठ्यपुस्तके दत्तमस्ति तत् ज्ञातव्यं भवति। यथा शिक्षकाणां ज्ञानस्य संवर्धनम्। आदौ शिक्षकः पठेत्, तत्र कः विषयः दत्तः अस्ति। अनन्तरं कक्षायाः उच्चस्तरीय छात्राणां ज्ञानविस्तारः। यतोहि पूर्वमेव उक्तं, कक्षायां भिन्न भिन्न स्तरीयाः छात्राः भवन्ति। केचन उच्चस्तरीयाः छात्राः भवन्ति, ते पाठ्यविषयं पूर्वं पठितवन्तः, पूर्वं जानन्ति। तेषां कृते विशेषतया एतादृशाः विषयाः पाठ्यपुस्तके दत्ताः भवन्ति। अनन्तरं पाठ्येतरविषयस्य पठनाभिक्षमतायाः विकासः। पाठ्यविषयः यः अस्ति तस्य अतिरिक्तविषयस्य पठनं कथं करणीयं, कथं नूतनज्ञानस्य प्राप्तिः भवेत्, तस्मिन् विषये अपि अत्र अवधानं दातव्यं भवति। अतः एषः विषयः अत्र स्थापितः भवति। अनन्तरं परीक्षात्मकभावनायाः दूरीकरणम्। एते विषयाः परीक्षार्थं न सन्ति इति पाठ्यपुस्तके लिखितम् अस्ति। अतः परीक्षात्मकदृष्टिः अत्र न भवति। अनन्तरं भाषिकक्षमतायाः विकासः। एतेन द्वारा यथा भाषिकविस्तारः इति विषयः अस्ति, तेन द्वारा भाषासम्बद्धविषयाणां ज्ञानम्, अनन्तरं नूतनज्ञानस्य संवर्धनम् इति एतानि उद्देश्यानि भवन्ति पाठ्यपुस्तकस्य अतिरिक्तसामग्र्याः। एवं वयं पाठ्यपुस्तकम् इत्यनेन किं ज्ञातवन्तः, कथं पाठ्यपुस्तकस्य प्रयोगः करणीयः तत् ज्ञातवन्तः। पाठ्यपुस्तकस्य पाठनात् प्राक् शिक्षकस्य मनसि कीदृशाः प्रश्नाः भवेयुः, तस्य समाधानं कथं प्राप्नुयुः इति वयं ज्ञातवन्तः। अधुना सहायकपुस्तकम् इति किम्, अस्मिन् विषये चर्चां कुर्मः। अत्र सहायकपुस्तकेन अभिप्रायः एवम् अस्ति, सहायकं च तत् पुस्तकम् इति सहायकपुस्तकम्। अर्थात् पठनकाले यत् सहायकं भवति, यत् पुस्तकं सहायकं भवति तत् सहायकपुस्तकम्। कस्यापि विषयस्य अवगमने, बोधने, स्पष्टीकरणे च यत् पुस्तकं साहाय्यं करोति तत् सहायकं पुस्तकं भवति। एतस्य सहायकपुस्तकस्य कापि निर्दिष्टा सीमा न भवति, एतत् ज्ञातव्यम्। विषयस्य स्पष्टता एतस्य लक्ष्यं भवति। एतादृशे पुस्तके प्रायः अभ्यासाः नैव भवन्ति। अनन्तरं सहायकपुस्तकविषये केचन अवधातव्याः अंशाः भवन्ति। यथा सहायकपुस्तकं कक्षायां पाठनाय नैव भवति। कक्षायां वयम् एतस्य पाठनं न कुर्मः। सहायकपुस्तके प्रायेण अभ्यासप्रश्नाः न भवन्ति। अपठितावबोधनार्थं
सहायकपुस्तकानि आवश्यकानि भवन्ति। पुनः सहायकपुस्तकस्य भाषा सरला भवति। अनन्तरं सहायकपुस्तकं संशयस्य उपस्थापकं नैव भवति। सहायकपुस्तकं पठित्वा पुनः संशयः जायते इति न भवति। तत्र संशयस्य निवारणार्थमेव वयं सहायकपुस्तकं स्वीकुर्मः। एवमेव सहायकपुस्तकस्य प्रमुखप्रकारद्वयं भवति। प्रथमं पाठसम्बद्धानि सहायकपुस्तकानि। पाठे ये विषयाः सन्ति तेषां विषयाणाम् आधारेण सहायकपुस्तकं भवति। अपरं भवति व्याकरणसम्बद्धानि सहायकपुस्तकानि। एवं विशेषतया सहायकपुस्तकस्य भागद्वयं वयं प्राप्नुमः। अधुना पाठसम्बद्धानि सहायकपुस्तकानि कानि अथवा एतस्य लक्ष्यं किं तत् पश्यामः। यथा अभिज्ञानशाकुन्तलनाटकस्य कश्चन अंशः यदि पाठे अस्ति तर्हि अभिज्ञानशाकुन्तलनाटकं सहायकपुस्तकं भवति। तेन सम्बद्धं कालिदासस्य परिचयात्मकं पुस्तकं सहायकं पुस्तकं भवति। अनन्तरं यदि वयं व्याकरणसम्बद्धानि सहायकपुस्तकानि कानि इति पश्यामः अथवा कीदृशानि इति पश्यामः तर्हि पूर्वमेव उक्तं यत् पाठे विद्यमानानां सन्धिपदानां ज्ञानाय सन्धिपुस्तकं सहायकपुस्तकं भवति। तथैव समस्तपदानां च ज्ञानाय अथवा समासविषयं ज्ञातुं समाससम्बद्धपुस्तकं सहायकपुस्तकं भवति। एवं अत्र ध्यातव्यं भाषाशिक्षणसन्दर्भे पाठ्यपुस्तकं सहायकपुस्तकं च एकम् आधारभूतं साधनम् अस्ति, न तु केवलं साधनं। शिक्षकस्य छात्रस्य च कृते पाठ्यपुस्तकं पठनसामग्री अस्ति। लिप्याधारिता एषा सामग्री पठनकौशलस्य विकासाय मुख्यं साधनं भवति। पुनः भाषायां पूर्णाधिकारप्राप्तये पाठ्यपुस्तकं सहायकं भवति। पाठ्यपुस्तकस्थस्य विषयस्य स्पष्टीकरणार्थं सहायकपुस्तकानि आवश्यकानि भवन्ति। एवं वयं पाठ्यपुस्तकं पुनः सहायकपुस्तकं किम् उद्देश्यं किं लक्ष्यं च किम् इति ज्ञातवन्तः। सर्वेषां शिक्षकाणां कृते अयम् एव निर्देशः यत् कृपया पाठ्यपुस्तकस्य विषयस्य अवगमनाय प्रयत्नं कुर्वन्तु। नमस्कारः, धन्यवादः।